श्रीभूसमेतस्य ब्रह्मोत्सवः श्रीभूसमेतस्य ब्रह्मोत्सवः नानास्वरूपस्य ब्रह्मोत्सवः नादस्वरूपस्य ब्रह्मोत्सवः नान्दी पताका नागारिलहरिका गन्धे भदुन्दुभिध्वननेन घोषणम् नानादिगन्तागत देवहूतिका वन्दीभसन्दोह गोविन्दवन्दनम् सानन्तवाहनं सेवित्वबोधनं सानन्दकारकं साकल्यदायकम् पञ्चाहि वाहनं पापप्रहारणं प्रह्लाददायकं परमार्थसाधकम् पञ्चास्य वाहने परमात्मदर्शनं पञ्चाक्षबन्धनं पुरुषार्थपोषणम् मालोलसुतसती मरालवाहने महत्सुदर्शनं मन्दतापहरणम् मुक्तातपत्रेषु मधुहारिदर्शनं मधुरावलोकनं मालिन्यमोचकम् मुक्तास्रजासु मुरहरणदर्शनं मनोज्ञवाहने मधुरं मनोहरम् कल्पागमूले कलिदोषहारकं कञ्जाक्षवैभवं खलवंशनाशकम् समस्त भूपाल चतुरंत वाहने सानन्दजेगीय मानाद्य भूषणं सकल भुवनाधीश श्रीशस्य सेवया सम्पत्प्रदा भवति साम्राज्य लक्ष्मीः सन्तानलक्ष्मीः धनधान्यलक्ष्मीः वर्धतां वर्धतां नित्यशुभमङ्गलम् आश्चर्यमोहकम् आनन्दडिम्भकं सहजातमायाम् अनुगच्छतीव आलोकमात्रेण बहुमोहभञ्जकम् आनन्दकेतनम् अमरत्वरक्षकम् अक्षीणपक्षीन्द्रघनमूर्ध्नि संस्थितं कनकरत्नाञ्चितघनकीर्तिरञ्जितम् आमुक्तमाल्यदाहितबृन्दमालिकाम् आमोदिताखण्ड मनोज्ञविग्रहम् श्रीवैष्णवानां घनगानसंस्तुतं समस्तभक्ताघ विभूतमञ्चितम् सकलकल्याणकर शरणागतावनम् श्रीमारुतिस्थितं श्रितपक्षपातम् शान्तस्वरूपं शत्रुप्रहारं सौमित्रिवरदं शुभदप्रदानम् वनजासननुत वसन्तशोभनं वनमालि वैभवं विरजाविनोदम् विमलमन्त्रोच्चारणादिभिर्वन्दितं विगततापत्रयं वन्दे मुदा सदा विगततापत्रयं वन्दे मुदा सदा अगजा सहोदरम् अलघुस्वभावम् ऐरावतारूढम्
रूढममरादिवन्दितम् अक्षीणदाक्षिण्य गजेन्द्रमोक्षणमनन्तशोभायुत श्रीचक्रधारिणम् आदित्यतेजस्थमानन्दनिलयम् आरोग्यदायकं मामण्डलप्रभम् अनवरत वेदार्थतत्त्वप्रबोधकम् अञ्जनातनयाद्यमेयस्सुदेशिकम् शीतांशुतेजस्थसुमनोहरं परं सस्यादिवर्धकं सन्दीप्ततेजसं श्रीवार्धिकन्या सहजातभासुरं सन्तापहारकं सुमनोज्ञरोचिषम् मा भूसमेतः मदनस्य मदनः मारस्य तातः सुरथोपविष्टः मनोरथानां ददतां वरिष्ठः मुक्तिप्रदो मनोभीष्टफलदाता कमनीय अश्वस्थितकल्की स्वरूपी करुणास्वरूपः कलिदोषहारी कल्याणदायकः कमलासती प्रियः कञ्जाक्षदेवस्य कृपां लभन्ताम् ब्रह्माध्वरे मङ्गलचक्रपूजा ब्रह्मोत्सवान्ते महनीय सेवा वराहमूर्तेः निकटे पवित्रे वरोवरार्हः वरदोस्तु नित्यम् गोविन्द ब्रह्मोत्सव घनपूर्णवैभवं गरुडध्वजस्य गगनावरोहणं गोविन्द कीर्तनं घनघोषतोषणं गेहं गतः भक्त जनौघमेघाः श्रीवेङ्कटेशस्य ब्रह्मोत्सवक्रतुः श्रियं प्रयच्छेत् सुखमातनोतु सद्बुद्धिसन्मार्ग समाश्रयं च सदा भवेत् संश्रितधार्मिकेषु